दशकम् 9 भुवनेश्वरी दर्शनम्। एकार्णवेऽस्मिन् जगति प्रलीने दैत्यौ हरिर्ब्रह्मवधूत्यतौ तौ जगान देवी त्वदनुग्रहेण त्वदिच्छयैवागमदत्र रुद्रः एको विमानस्तरसा गतः त्रिमूर्त्यविज्ञातगतिस्त्वदीयः त्वत्प्रेरिता आरुरुहुस्तमेते स चोत्पतन् व्योम्नि चचार शीघ्रं वैमानिका चोद्गतयः सशक्रं दिवं सपद्मोद्भवत् सत्यलोकं स रुद्रकैलासममी स विष्णु वैकुण्ठमप्युत्पुलका अपश्यन् अदृष्टपूर्वानितरां स्त्रीमूर्तीन् स्थानानि तेषामपि दृष्टवन्तः त्रिमूर्तयस्ते च विमोहमापुः प्राप्तो विमानश्च सुधा समुद्रम् त्वद्भ्रूलतालोलतरङ्गमालं त्वदीयमन्दस्मितचारुपेनं त्वन्मञ्जुमञ्जीरमृदुस्वनाड्यं त्वत्पादयुग्मोपमसौख्यदं च तन्मध्यतस्ते ददृशुर्विचित्रप्राकारनानातृलतापरीतं स्थानम् मणिद्वीपमदृष्टपूर्वं क्रमात् शिवे त्वां च सखी समेतां ज्ञात्वा धृतं त्वां हरिराहदातः त्रिनेत्रधन्या वयमद्य नूनं सुधा समुद्रोऽयमनल्पपुण्यैः प्राप्या जगन्मातृनिवासभूमिः सादृश्यते रागिजनैरदृश्या मञ्चे निषन्ना बहुशक्तियुक्ता एषैव दृक् सर्वमितं च दृश्यम् अहेतुरेषा खलु सर्वहेतुः बालः शयानो वटपत्र एकार्णवे पश्यमिमां स्मितास्यां ययैव मात्रा परिलालितोऽहं येनां समस्तार्तिहरां व्रजेम रुद्यामहे द्वारियतिस्तुवामः तत्र स्थिता एव वयं महेशीं इत्यच्युतेनाभिहिते विमानः त्वद्गोपुरद्वारमवाप देवी आयां यहं चित्तनिरोधरूपविमानतस्ते पदमद्वितीयं न केनचित्रोद्धगतो भवानी त्वामेव मातः शरणं व्रजामि। ॐ श्रीमात्रे नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तु ते।